तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः। पूर्णायुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्बृन्दावनवासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिण नमस्कृति स जङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत्।